ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अथ षष्ठोऽध्यायः। ऋषिरुवाच इति तासां स्वशक्तीनां सतीनामः समेत्य सः प्रसुप्तलोकतन्द्राणां निशाम्य गतिमीश्वरः कालसंज्ञां तदा देवीं बिभ्रशक्तिमुरुक्रमः त्रयोविंशति तत्त्वानां गणं युगपदाविशत् सोऽनुप्रविष्टो भवश्चांसे रारूपेण तं गणं भिन्नं संयोजयामास सुप्तं कर्म प्रबोधयन् प्रबुद्धकर्मा दैवेन त्रयोविंशतिको गणः प्रेरितो जनयन् स्वाभिर्मात्राभिरधिपूरुषं परेण विशदा स्वस्मिन् मात्रया विश्वस्रगणः चुक्षोभ्यान्योन्यमासाद्य यस्मिन् लोकाश्चराचराः हिरण्मयः स पुरुषः सहस्रपरिवत्सरान् आण्डकोश उवासात्सु सर्वसत्त्वोपबिंहृतः स वै विश्वसृजां गर्भो देवकर्मात्मशक्तिमान् बिभद्वा भाजात्मनात्मानम् एकदा दशधा त्रिधा एष हृशेष सत्त्वानाम् आत्मांश परमात्मनः आद्योऽवतारो यत्रासौ भूतग्रामो विभाव्यते साध्यात्मसाधिदैवश्च साधिभूत इति त्रिधा विराट् प्राणो दशविध एकधा हृदयेन च स्मरन् विश्वसृजामीशो विज्ञापितमेधुष च विराजमदपत्स्वेन तेजसैषां विवृत्तये अध तस्याभिधस्तस्य कदिच्छायदनानिह निरभिद्यन्द देवानां तानि मे गददशृणु तस्याग्निरास्यं निर्भिन्नं लोकपालो विशत्पदं वाजा स्वांशेन वक्तव्यं ययासौ प्रतिपद्यते निर्भिन्नं तालुवरुणो लोकपालो विशद्धरेः जिह्वयांशेन च रसं यायासु प्रतिपद्यते निर्भिन्ने अश्विनौ नासे विष्णोराविशदां पदं घ्राणेनांशेन सङ्गन्धस्य प्रतिपत्तिरत्तदो भवेत् निर्भिन्ने अक्षिणी त्वष्टा लोकपालो विशद्विभोः चक्षुषांशेन रूपाणां प्रतिपत्तिर्यदो भवेत् निर्भिन्नान्यस्य चर्माणि लोकपालो निलो विशत् प्राणेनांशेन संस्पर्शं येनासौ प्रतिपद्यते कर्णावस्य विनिर्भिन्नौ दिष्ण्यं स्वं दिविशुर्दिशः श्रोत्रेणांशेन शब्दस्य सिद्धिं येन प्रपद्यते त्वच्चमस्य विनिर्भिन्नां विविशुर्दिष्ण्यमोषधीः अंशेन रोमभिकन्दुं यैरस्वौ प्रतिपद्यते मेढं तस्य विनिर्भिन्नं स्वधिक्ष्णं क उपाविशत् रेतसांशेन येनासां आनन्दं प्रतिपद्यते गुदं पांसो विनिर्भिन्नं मित्रो लोकेश आविशत् पायुनांशेन येनासौ विसर्गं प्रतिपद्यते हस्तावस्य विनिर्भिन्ना विन्द्रस्वर्पदिराविशत् वार्तयाशेन पूरुषो यया वृत्तिं प्रपद्यते पादावस्य विनिर्भिन्नौ लोकेशो विष्णुराविशत् गत्या स्वंशेन पुरुषो यया प्राप्यं प्रपद्यते बुद्धिं चास्य विनिर्भिन्नं वागीशो दिष्णमाविशत् बोधेनांशेन बोधव्य प्रतिपत्तिरुक्तो भवेत् हृदयं चास्य निर्भिन्नां चन्द्रमादिष्णमाविशत् मनसांशेन येनासौ विक्रियां प्रतिपद्यते आत्मानं चास्य निर्भिन्नम् अभिमानो विशत्पदं कर्मणांशेन येनासौ कर्तव्यं प्रतिपद्यते सत्वं चास्य विनिर्भिन्नं महान् दिष्णमुपाविशत् चित्तेनांशेन येनासौ विज्ञानं प्रतिपद्यते शीष्णोऽस्य दौतरापद्भ्यां खं नाभेरुदपद्यत गुणानां वृत्तयो येषु प्रतीयन्ते सुरादयः आत्यन्तिकेन सत्त्वेन दिवं देवा प्रपेदिरे धरां रजस्वभावेन पणयो ये च ताननु तार्तियेन स्वभावेन भगवानाभिमाश्रिताः उभयोरनन्दरं व्योम
ये रुद्रवार्षदां गणाः मुगतो वर्तद ब्रह्म पुरुषस्य कुरुद्वः यस्तून्मुगत्वाद्वर्णानां मुख्यो भूद्ब्राह्मणो गुरुः बाह्यभ्यो वर्तद क्षत्रं क्षत्रियस्तदनुव्रतः यो जादस्त्रायदे वर्णान् पौरुषः कण्डकक्षकात् विशो वर्तन्त तस्योर्वोर्लोकवृत्तिकरिर्विभोगो वैश्यस्तदुद्भवो वार्तां नृणां यः समवर्तयद् पद्भ्यां भागवतो जज्ञे शुश्रूषा धर्मसिद्धये तसां तादः पुरा शूद्रो यद्धृत्या तुष्यते हरिः एते वर्णा स्वधर्मेण यजन्ति स्वगुरुं हरिं श्रद्धयात्मविशुद्ध्यर्थं यज्जाता सकवृत्तिभिः एतक्षत्तर्भगवतो दैवकर्मात्मरूपिणः कश्रद्धध्यातुपकाकर्तुं योगमाया बलोदयम् अथाभिकीर्तयाम्यङ्ग यथा मदि यथा श्रुतं कीर्तिं हरे स्वां सत्कर्तुं गिरमन्याभिधासतीम् एकान्तलाभं वजसो नुपुंसां शुक्लोमलौगे गुणवादमाकुः शूतेश्च विद्वद्भिरुपाकृतायां कदा सुधायाबुपसंप्रयोगम् आत्मानुवसितो वत्स महिमा कविनादिना संवत्सरः सहस्रान्ते धिया योगविपक्वया अधो भगवतो माया मायिनामभिमोहिनी यत्स्वयं चात्मवर्त्मात्मा न वेद किमुपाता परे यदो प्राप्यन्यवर्तन्त वाजश्च मनसा सखा अहं चान्य इमे देवास् तस्मै भगवते नमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे षष्ठोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।